हरि ओम ओं जातवेदसे सुनवाम सोममराति अत निजहाति वेदः सनः परसदति दुर्गाणि विश्वानावेव सिन्धुदुरितात्यग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गा देवीगुं शरणमहं प्रपद्ये सुतरसे तरसे नमः अग्ने त्वं पारयानभ्यो अस्माथं स्वस्तिभिरति दुर्गाणि विश्वा पोश्च प्रोत्थि बहुलान ओर्बिभवातो गायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुं न नावाधुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोज्यभित्वा तनूनाम् पृतनाजितगुं समानमुग्रमग्निगुं हुवेम परमाथ सदस्थात् सनः परसदति दुर्गाणि विश्वाक्ष्यामदेवो अतिदुरितात्यग्निः प्रत्नसि कमिड्य अध्वरेषु शना च होता नभ्यश्च शस्यि स्वां च अग्ने तनुवं पिप्रयस्मास्मभ्यं च शोभगाय माययस्व गोभिर्जुष्टं मयुजो निषिक्तं तवेन्द्रं विष्णोरनुसञ्चरेम नाकस्य पृष्ठमसि संवसानो वैष्णवीं लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमार्यै धीमहि तन्नो दुर्गे प्रचोदयात् हरिः ओम। हरिः ओम श्री गुरुभ्यो नमः। ओम जासा पद्मासनस्थां विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनवरनमिता शुभ्रवस्त्रोत्तरीयाम् लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमङ्गलयुक्ताम्। ॐ हिरण्यवर्णां हरिणीं सुपर्ण